तव मन्त्रकृतो मन्त्रैः दूरात् प्रशमितारिभिः प्रत्यादिश्यन्त इव मे दृष्टलक्ष्यभिदशराः प्रत्यादिश्यन्त इव प्रत्यादिश्यन्ते प्रत्यादिश्यन्ते प्रति ब्रुवन्ते इत्यर्थः निराकुर्वन्ति इत्यर्थः तिरस्कुर्वन्ति निराकुर्वन्ति प्रत्यादिश्यन्ते इति अत्र कर्मणि प्रयोगः प्रत्यादिश्यन्ते के प्रत्यादिश्यन्ते शराः प्रत्यादिश्यन्ते शराः बाणाः आयुधानि इत्यर्थः शराः नाम अत्र आयुधानि आयुधानि बलानि बलम् इत्यर्थः सेना इत्यर्थः बलं सेना शौर्यं पराक्रमः इत्यर्थः पराक्रमः प्रत्यादिश्यते प्रत्यादिश्यन्ते शराः कस्य शराः मम शराः दिलीपः वदति किल इदानीं मम शराः मम आयुधानि मम सेना च तिरस्क्रियन्ते मम शराः कीदृशाः मम शराः दृष्टलक्ष्यभिदः दृष्टं यल्लक्ष्यं दृश्यते तदेव प्रहरति किल शरः आयुधं किं करोति आयुधं यल्लक्ष्यम् अस्माभिः दृश्यते तत्रैव आयुधप्रयोगं कर्तुं शक्नुमः आयुधेन वयं प्रहर्तुं शक्नुमः यन्न दृश्यते यल्लक्ष्यं न दृश्यते तत्र शरस्य कार्यं किम् आयुधस्य कार्यं किं सेनायाः कार्यं किं किमपि नास्ति दृष्टलक्ष्यभिदः शराः मे मम दृश्यलक्ष्यभिदः शराः नाम आयुधानि बलानि च सर्वमपि मम शौर्यं मम वीर्यं मम पराक्रमश्च प्रत्यादिश्यन्ते निराक्रियन्ते केन कैः मन्त्रैः निराक्रियन्ते कस्य मन्त्रैः तव मन्त्रैः कीदृशस्य तव मन्त्रकृतः तव हे वसिष्ठमुने मन्त्रकृतः तव मन्त्रैः निराक्रियन्ते मम शराः मम शराः तु दृश्यलक्ष्यभेदः सन्ति लक्ष्यं निर्दिशतु शरप्रयोगम् अहं कर्तुं शक्नोमि नो चेत् शरप्रयोगं कर्तुं न शक्नोमि आयुधस्य प्रयोजनं न भवति गदायुधस्य प्रयोजनं भवति धनुषः प्रयोजनं न भवति खड्गस्यापि प्रयोजनं न भवति भालायुधस्यापि प्रयोजनं न भवति ब्रह्मास्त्रादि अस्त्राणामपि प्रयोजनं न भवति यावता लक्ष्यं न दृश्यते परन्तु मन्त्रकृतः तव मन्त्राः कीदृशाः इति पृष्टे दूरादेव प्रशमितारयः सन्ति मन्त्राः कीदृशाः दूरादेव परोक्षभूत शत्रवः अपि प्रशमिताः भवन्ति अरिः शत्रुः अरयः शत्रवः शत्रवः दूरात् एव प्रशमिताः सन्ति यैः तैः इति दूरात् प्रशमिताः अरयः यैः ते दूरात् प्रशमितारयः तैः दूरात् प्रशमितारिभिः इति अत्र बहुव्रीहिसमासः दूरात् प्रशमितारिभिः अदृष्टशत्रूणामपि प्रहरणं भवति निर्हरणं भवति प्रशमनं भवति इत्यर्थः मन्त्रेणेव मन्त्रप्रयोगेनैव वसिष्ठः कीदृशः महामुनिः मन्त्रकृत् सः मन्त्रकृत् न मन्त्रद्रष्टा झटिति तस्मिन् क्षणे एव समकाले एव मन्त्रस्य निर्माणं कर्तुं वसिष्ठ निर्मितमन्त्राणां शक्तिः भवति शक्तेः पराकाष्ठा इति मन्त्रकृतः तव मन्त्रैः दूरात् प्रशमितारिभिः मन्त्रैः दृष्टलक्ष्यभिदः मे शराः प्रत्यादिश्यन्ते इव मम सेनायाः प्रयोजनं नास्ति मम शौर्यस्य प्रयोजनं नास्ति
मम पराक्रमस्य प्रयोजनं नास्ति सर्वं त्वया एव कृतमस्ति शत्रुजयः मया प्रयोगेण एव सिद्ध्यति इत्यर्थः दूरात् परोक्षे एव प्रशमितारिभिः मन्त्रान् कृतवान् मन्त्रकृत् सुकर्म पाप मंत्र पुण्येषु कृञः इति क्विप् क्विप् इति कश्चित् प्रत्ययः कृप् प्रत्ययः अस्ति तत्र तत्र विशेषः कः इति पृष्टे लशक्वतद्धिते इत्यनेन ककारस्य लोपः हलन्त्यम् इत्यनेन पकारस्य लोपः वि इत्यवशिष्यते वि इत्यत्र वेरपृक्तस्य इति वेहे अपि लोपः किम् अवशिष्यते किमपि न अवशिष्यते संपूर्ण लोपः भवति संपूर्ण लोपः भवति प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रेण यद्यपि पूर्णतया प्रत्ययः लुप्तः अस्ति प्रत्ययस्य कार्यं तु करोत्येव इदानीं कृञ् इति कृ इति धातुरस्ति क्विप् योजनेन कृ इत्येव भवति क्विप् क्विप् पूर्णतया लुप्यते इति कृत्वा कृ एव अवशिष्यते इदानीं कृ कृदन्तं भवति इदानीं कृ कृदन्तं भवति सुकर्म पाप सुकर्मकृत् पापकृत् मन्त्रकृत् पुण्यकृत् इति कृ इति यदा ह्रस्वः अस्ति तदा तकारस्य आगमः तत्र भवति तकारः युज्यते इति कृत्वा पुण्यकृत् अत्र मन्त्रकृत् इति सिद्धि रूपसिद्धि क्विप् इति विशेषप्रत्ययः तस्य मन्त्रकृतः मन्त्राणां स्रष्टुः मन्त्रनिर्माणं कर्तुं शक्नोति इत्यर्थः प्रयोक्तुः वा मन्त्रस्रष्टा मन्त्र प्रयोक्ता अपि वसिष्ठः एव तव मन्त्रैः कर्तृभिः नाम अत्र वाक्ये कर्ता अस्ति मन्त्रैः कर्तृभिः इति कर्मणि प्रयोगः इति कर्तृकर्मणोः तृतीया इति सूत्रेण अत्र तृतीया भवति मन्त्रैः कर्तृभिः दृष्टं प्रत्यक्षं यल्लक्ष्यं तन्मात्रं भिन्दन्ति इति दृश्यलक्ष्यभिदः मे शराः प्रत्यादिश्यन्ते इव प्रत्यादिश्यन्ते निराक्रियन्ते इव वयमेव समर्थाः किमेभिः पिष्टपेशकैः इति निराक्रियन्ते इव इति उत्प्रेक्षा मम आयुधस्य मम अस्त्रशस्त्राणां प्रयोजनं नास्ति प्रत्यादेशो निराकृतिः इत्यमरः त्वन्मन्त्रसामर्थ्यादेव नः अस्माकं पौरुषं फलतीति भावः तव मन्त्रकृतो मन्त्रैः दूरात् संयमितारिभिः प्रशमितारिभिः इत्यस्य संयमितारिभिः इति अत्र अस्ति समार्थः प्रत्यादिश्यन्ते एव मे दशलक्षभेदशराः तव मन्त्रैः मम आसुगाः स्वव्यापारात् प्रत्याख्यायन्ते इव मम आसुगाः आसुगः नाम बाणः क्षिप्रं गच्छति आसु गच्छति बाणः कथं गच्छति बाणः अतिवेगं गच्छति इति बाणः धनुषः मुक्तः बाणः अतिवेगं गच्छति इति कृत्वा आसुगः इति तस्य वाचि तव मन्त्रैः मम आसुगाः स्वव्यापारात् प्रत्याख्यायन्ते प्रति आख्यायन्ते प्रत्याख्यायन्ते निराक्रियन्ते इत्यर्थः நீ போக வேண்டாம் அப்படிங்கிறது உனக்கு வேலை இல்லை நானே பண்ணி மந்திரங்கள்லாம் வந்து இந்த அஸ்திரங்களுக்குலாம் வேலை இல்லைங்க ஏதாவது நாங்களே பார்த்துக்கிறோம் அப்படின்னு तव मन्त्रैः मम असुराः स्वव्यापारात् प्रत्याख्यायन्ते इव अस्त्रमन्त्रप्रणेतुः मन्त्रप्रकाशकस्य यतः योजनसतादपि निवर्तितशत्रुभिः योजनसदूरात् प्रशमितारिभिः निवर्तितशत्रुभिः शरास्तु लोचनगोचरगत
सरव्यवेधिनः सरव्यः नाम टार्गेट् वेधिनः नाम भेदिनः इत्यर्थः शरास्तु लोचनगोचर दृष्टलक्ष्यभिदः इत्यर्थः लोचनगत शरव्यवेधिनः इति पुरुषकृत आपत्प्रतीकारलक्षणम् देवकृतायास्तु तत्र पुरुषकृत मानुषीणाम् इत्यस्ति किल मानुषीणाम् आपदां प्रतिहर्ता त्वमसि त्वन्मन्त्रैः मन्त्रैः प्रतिहर्ता असि इदानीम् अग्रे कथं दैवीनाम् आपदां प्रतिहर्ता इति वदति तव मन्त्रकृतो मन्त्रैर्दूरात् प्रशमितारिभिः इत्यादिश्यन्त इव मे वृषलक्षभिधसराः हे गुरो भवान् स्वमन्त्रप्रयोगैः परोक्षे एव मम शत्रून् विनाशयति मम बाणास्तु तेषु पृष्ठपेषणन्यायेन व्यर्थाः इव भवन्ति यतः ते प्रत्यक्षमेव शत्रून् विनाशयन्ति